उवाच दृष्ट्वा तु पाण्डवानीकम् यूतं दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत् वश्येतां पाण्डुपुत्राणाम् आचार्याहरीशनु यूतां द्रुपदपुत्रेण तव शिष्येण जीवता अत्र शूरा महेश्वास भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथाः दृष्टकेतुस्ते विधान काश्यराजश्च वीर्यवान् कुरुजित्कुन्दिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये शान्तिकोत्तमः नायका मम सैन्यस्य संज्ञातां प्रमीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च सौम्यजयद्रथ अन्ये च बहवः शूरा मदस्येत्य जीविताः नानाशस्त्रप्रहरण सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं चिदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा पापमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सङ्गणयन् हर्षम् पुरुवृद्धपितामहः सिंहनादं विनश्योच्छै शङ्खं दक्ष्णौ प्रतापवान् ततश्चन्द्रश्च तेजश्च कनकानवगोमुखाः सहसैवाभ्यरम्यन्त सशब्दस्तु मुलोद्भवत् ततश्चैतेर्भयैर्लुप्ते महति स्यन्दने स्थितौ माधवा पाण्डवाश्चैव दिव्यौ शङ्खौ पृथग्मधु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौत्रं दत्तौ महाशङ्खं भीष्मकर्मा मृगोदरा अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमण्डलशोभितः
पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सभीष्टता चतुरान् सुहृदस्यैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेय सर्वान् हृदया परया विष्टा विषीदन्यतमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं प्रवशिष्यति देवनृत्य शरीरे मे रोमहर्षश्च जायते गाण्डीवं च देहस्तात् स्वस्यैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामस्ते काङ्क्षितं नो राज्यं भोगासुखानि च यामेव स्थितायुष्ये प्राणाभ्यस्वादनानि च आचार्यपितरपुत्र सदैव च पितामहः मातुलान् चतुरान् पौत्र सम्बन्धिनस्तदा एतानहन्तुमिच्छामि यतोऽपि मधुसूदन अवित्रैलोक्यराज्यस्य हेतो किं नु मही कृते न हत्यदासराक्षान्न का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैदानाददायिनः तस्मान्नर्हा वयं हन्तुं दासराष्ट्रान् स्वबान्धवान् स्वजनं हि गतं हत्वा सुखिनः माधव यद्यप्येनेन पश्यन्ति लोकोपहतचेतसा कुलक्षयकृतं दोषं मित्रद्रोहेण पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मेण ते कुलं कृष्ण अधर्मो भगवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाग्नेय जायते वर्णसङ्करः सङ्करो नरकायेव कुलज्ञानां कुलस्य च पदस्थितिधरौ हेषां दुष्टपिण्डोदकक्रिया दोषैरेले कुलज्ञानां वर्णसङ्करकारकै उत्साह्यन्ते जातिधर्म कुलधर्मास्य शाश्वता अहो बलमहत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यता यदि मामवृतीकार अशस्त्रं शस्त्रपाणय दासराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनगृहन्धे रथोपस्थाभाविशृत्य शतरं शापं योगं कृष्णमानसा श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। Thank you.